त एकदात मुनयः प्रातर्हुतहुताग्नयः सत्कृतं सोतमासेनं प्रपच्छुरिदमादरात् ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूता परावरविदो विदुः वेत्थ त्वं सौम्य तत्सर्वम् तत्त्वतस्तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितम् पुंसामेकान्ततः श्रेयः तन्नः शंसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः मन्दासु मन्दमतयो मन्दभाग्यायुपद्रुताः भूरीणि भूरि कर्माणि श्रोतव्यानि विभागशः अतः साधोऽत्र यत्सारम् समुद्धृत्य वनेशया ब्रूहि न श्रद्दधानानाम् येनात्मा सम्प्रसेदते सूत जानासि भद्रम् ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानाम् अर्हस्यङ्गानुवर्णितुम् यस्यावतारो भूतानाम् क्षेमाय च भवाय च आपन्न संस्कृतिम् घोराम् यन्नाम विवशो गृणन् ततः सद्यो विमुच्येत यद्विभेति स्वयं भयम् यत्पादसंश्रयासूता मुनय प्रशमायनाः सद्यः पुनन्त्युपस्पृष्टाः स्वर्धुन्यापोऽनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेऽद्यकर्मणः शुद्धिकामो न शृणुयात् यशः कलिमलापहम् तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि न श्रद्दधानानाम् लीलया ददतः कलाः अथाख्या हि हरिर्धीमन् अवतारकथा शुभाः लीला विदधत स्वैरम् ईश्वरस्यात्ममायया वयम् तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वताम् रसज्ञानाम् स्वादु स्वादु पदे पदे कृतवान् किल वेद्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढकपटमानुषः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसेनाम् दीर्घसत्रेण कथायाम् साक्षणा हरेः त्वम् नः सन्दर्शितो धात्रा दुस्तरम् निस्थितिर्षताम् कलिम् सत्त्वहरम् पुंसाम् कर्णधार इवार्णवम् ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणे स्वाम् काष्ठामधुनोपेते धर्मः कम् शरणम् गतः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषीयोपाख्याने प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः भगवत कथा और भगवत भक्ति का माहात्म्य। व्यास उवाच इति सम्प्रश्न संहृष्टो विप्राणमरौ महर्षणिः प्रतिपूज्य वचस्तेषाम् प्रवक्तुमुपचक्रमे। सूत उवाच यम् प्रव्रजन्तमनुपेतमपेतकृत्यम् द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तर्वोऽभिनेदुः तम् सर्वभूतहृदयम् मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितीर्षताम् तमोन्धम् संसारिणम् करुणयाः पुराणगुह्यम् तम् व्याससूनुमुपयामि गुरुम् मुनीनाम् नारायणम् नमस्कृत्य नरम् चैव नरोत्तमम् देवीम् सरस्वतीम् व्यासम् ततो जयमुदीरयेत्। मुनयः साधु पृष्टोऽहम् भवद्भिर्लोकमङ्गलम् यत्कृता कृष्ण सम्प्रश्नो येनात्मा सुप्रसेदते स वै पुंसाम् परो धर्मो यतो भक्तिरदोक्षजे अहेतुक्य प्रतिहता ययात्मा सम्प्रसेदते वासुदेवे भगवते भक्तियोगः प्रयोजितः
जनयत्याशु वैराग्यम् ज्ञानम् च यत हेतुकम् धर्मस्वनुष्ठितः पुंसाम् विश्वक्सेन कथासु यः नोत्पादयेद्यदि रतिम् श्रम एव हि केवलम् धर्मस्य ह्यापवर्गस्य नार्थोऽर्थायोपकल्पते नार्थस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः कामस्य नेन्द्रिय प्रीतिः लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यश्चेह कर्मभिः वदन्ति तत्तत्त्वविदः तत्त्वम् यज्ञानमद्वयम् ब्रह्मेति परमात्मेति भगवानिति शब्द्यते तच्छ्रद्दधानाम् मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानम् भक्त्या श्रुतगृहीतया अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम् तस्मादेकेन मनसा भगवान् सात्वताम् पतिः श्रोतव्य कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा यदनुध्यासिना युक्ताः कर्म ग्रन्थि निबन्धनम् छिन्दन्ते को विदास्तस्य को न कुर्यात् कथारतिम् शुश्रूषो श्रद्दधानस्य वासुदेव कथा रुचिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवणात् शृण्वताम् स्वकथाम् कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यवद्राणि विधुनोति सुहृत्सताम् नष्टप्रायेष्वभद्रेषु नित्यम् भागवत सेवया भगवत्युत्तमश्लोके भक्तिर्भवति नैष्ठिकी तदा रजस्तमो भावाः कामलोभादयश्च ये चेत एतैरनाविद्धम् स्थितम् सत्त्वे प्रसीदते एवम् प्रसन्न मनसो भगवद्भक्तियो गतः भगवत्तत्त्वविज्ञानम् मुक्तसङ्गस्य जायते भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे अतो वै कवयो नित्यम् भक्तिम् परमया मुदा वासुदेवे भगवते कुर्वन्त्यात्मप्रसादनेम् सत्त्वम् रजस्तम इति प्रकृतिर्गुणास्ते युक्तः परः पुरुष एक इहास्य धत्ते स्थित्यादये हरिविरिञ्चि हरेति संज्ञाः श्रेयांसि तत्र खलु सत्त्वतनुर्नृणाम् स्युः पार्थिवाद्दारुणो धूमः तस्मादग्निस्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वम् यद्ब्रह्मदर्शनम् भेजिरे मुनयोथाग्रे भगवन्तमधोक्षजम् सत्त्वम् विशुद्धम् क्षेमाय कल्पन्ते येनुतानिह मुमुक्षवो घोररूपान् हित्वा भूतपते नथ नारायणकलाशान्ता भजन्ति यनसूयवः रजस्तमप्रकृतयः समशीला भजन्ति वै पितृभूतप्रजेशादीन् श्रियैश्वर्यप्रजिप्सवः वासुदेवपरा वेदा वासुदेवपरा मखाः वासुदेवपरा योगा वासुदेवपराः क्रियाः वासुदेवपरम् ज्ञानम् वासुदेवपरम् तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः स एवेदम् ससर्जाग्रे भगवानात्ममायया सदसद्रूपया चासो गुणमय्या गुणौ विभुः तया विलसितेष्वेषु गुणेषु गुणवान्निव अन्तः प्रविष्ट आभाते विज्ञानेन वृजिम्भितः यथा व्यवहितो वह्निः दारुष्वेकः स्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावै भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन लोकान् वैलोकभावनः लीलावतारानुरतो देवतिर्यङ्नरादिषु इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषयोपाख्याने द्वितीयोऽध्यायः।
अथ तृतीयोऽध्यायः। भगवान के अवतारों का वर्णन। सूत उवाच जगृहे पौरुषम रूपम् भगवान् महदातिभिः सम्भूतम् षोडशकलम् आदौ लोकसृक्षया यस्याम् वसिषयानस्य योगनिन्द्राम् वितन्वतः नाभिहृदाम्बुजादासीत् ब्रह्मा विश्वसृजाम् पतिः यस्यावयवसंस्थानै कल्पितो लोकविस्तरः तद्वै भगवतो रूपम् विशुद्धम् सत्त्वमूर्जितम् पश्यन्त्यदो रूपमदभ्रचक्षुषा सहस्रपादोर्भुजाननाद्भुतम् सहस्रमूर्धश्रवणाक्षिनास्तिकम् सहस्रमौल्यम् वरकुण्डलोल्लसत् एतन्नावताराणाम् निधानम् बेजमव्ययम् यस्यांशांसे न सृज्यन्ते देवतिर्यङ्नरादयः स एव प्रथमम् देवः कौमारम् सर्गमास्थितः चचार दुश्चरम् ब्रह्मा ब्रह्मचर्यमखण्डितम् द्वितीयम् तु भवायास्य रसातलगताम् महीम् उद्धरिष्यन्नुपादत्त यज्ञेश सौकरम् वपुः तृतीयम् ऋषिसर्गम् च देवर्षित्वमुपेत्य सः तन्त्रम् सात्वत्तमाचष्ट निष्कर्म्यम् कर्मणाम् यतः तुर्ये धर्मकलासर्गे नरनारायणावृषे भूत्वात्मोपशमोपेत अकरो दुश्चरम् तपः पञ्चमः कपिलो नाम सिद्धेशः कालविप्लुतम् प्रोवाचासुरये साङ्ख्यम् तत्त्वग्रामविनिर्णयम् षष्ठे अत्रेरपत्यत्वम् वृतः प्राप्तो न सूयया आन्वेक्षिके मलक्कार्य प्रह्लादादिव्य ऊचिवान् ततः सप्तम आकूत्याम् रुचिर्यज्ञोऽभ्यजायत स यामाद्ये सुरगणे रपात्स्वायम्भुवान्तरम् अष्टमे मेरुदेव्याम् तु नाभिर्जात उरुक्रमः दर्शयन् वर्त्मधीराणाम् सर्वाश्रम नमस्कृतम् ऋषिभिर्याचितो भेजे नवमम् पार्थिवम् वपुः दुग्धे मामोषधिर्विप्रा तेनायम् स उषत्तमः रूपम् स जगृहे मात्स्यम् चाक्षुषो दधि सम्प्लवे नाभ्यारोप्य महीमय्याम् अपाद्वैवस्वतम् मनुम् सुरासुराणाम् मुदधिम् मत्नता मन्दराचलम् दध्ने कमठरूपेण पृष्ठ एकादशे विभुः धान्वन्तरम् द्वादशमम् त्रयोदशममेव च अपाययत्सुरानन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशम् नारसिंहम् बिभ्रद्दैत्येन्द्रमूर्जितम् ददार कर्जरवक्षस्य एरकाम् कटकृद्यथा पञ्चदशम् वामनकम् कृत्वा गादध्वरम् बलेः पदत्रयमयाचमानः प्रत्यादित्सुस्त्रिविष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्तकृतवः कुपितो निक्षत्रामकरोन्महीम् ततः सप्तदशे जातः सत्यवत्याम् पराशरात् चक्रे वेदतरो शाखा दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहादीने चक्रे वीर्याण्यतः परम् एकोनविंशे विंशतिमे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविते भुवौ भगवान् हरद्भरम् ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषाम् बुद्धो नाम्ना जनसुतः कीकटेषु भविष्यते अथासो युगसन्ध्यायाम् दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्किर्जगत्पतेः अवताराय सङ्ख्येया हरे सत्त्वनिधिर्द्विजाः यथा विदासिनः कुल्याः सरसस्यु सहस्रशः ऋषयो मनवो देवा मनुपुत्रा महोजसः कलाः सर्वे हरेरैव सप्रजापतयस्तथा एते चांशकला पुंसः कृष्णस्तु भगवान् स्वयम् इन्द्रारिव्याकुलम् लोकम् नृडयन्ति युगे युगे जन्म गुह्यम् भगवतो य एतत्प्रयतो नरः सायम् प्रातर्गृणन् भक्त्या दुःखग्रामाद् विमुच्यते
एतद्रूपम् भगवतो यरूपस्य चिदात्मनः मायागुणैर्विरचितम् महदादिभिरात्मने यथा नभसि मेघौ घो रेणुर्वापार्थिवो निले एवं द्रष्टरदृश्यत्वम् आरोपितमबुद्धिभिः अतः परम् यदव्यक्तम् अव्यूढगुणव्योहितम् अदृष्टाश्रुतवस्तुत्वात् सजीवो यत्पुनर्भवः यत्रे मे सदसद्रूपे प्रतिषिद्धे स्वसंविदा अविद्ययात्मनि कृते इति तद्ब्रह्मदर्शनम् यद्येषोपरता देवे माया वैशारदे मतिः सम्पन्न एवेति विदुः महिम्नि स्वे महीयते एवम् जन्मानि कर्माणि यकर्तुरजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पतेः स वा इदम् विश्वममोघलीलः सृजत्यवत्यति न सज्जतिस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षड्वर्गिकम् जिघ्रति षड्गुणेशः न चास्य कश्चिन्निपुणेन धातुः अवेति जन्तुः कुमनीष ऊतिः नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटचर्यामिवाग्यः स वेदधातुः पदविम् परस्य दुरन्तवीर्यस्य रथाङ्गपाणेः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम् अतेह धन्या भगवन्त इत्थम् यद्वासुदेवेऽखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावम् न यत्र भूयः परिवर्त उग्रः इदम् भागवतम् नाम पुराणम् ब्रह्मसंहितम् उत्तमश्लोकचरितम् चकार भगवान् ऋषिः निःश्रेयसाय लोकस्य धन्यम् स्वस्तयन्महत् तदिहम् ग्राहयामास सुतमात्मवताम् वरम् सर्ववेदेतिहासानाम् सारम् सारम् समुद्धृतम् स तु संस्रावयामास महाराजम् परीक्षितम् प्रायोपविष्टम् गङ्गायाम् परेतम् परमर्षिभिः कृष्णे स्वधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशामेष पुराणार्कोऽधुनोदितः तत्र कीर्तयतो विप्रेर्षेर्भूरि तेजसः अहम् चाद्यगमम् तत्र निविष्ट तदनुग्रहात् सोऽहम् वस्रावयिष्यामि यथाधीतम् यथा मते इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषीयोपाख्याने तृतीयोऽध्यायः। अथ चतुर्थो अध्यायः। महर्षि व्यास का असंतोष। व्यास उवाच इति ब्रवाणम् संस्तूय मुनीनाम् दीर्घसत्रिणाम् वृद्ध कुलपते सोतम् बहुवृच शौनको ब्रवीत्। शौनक उवाच सूत सूत महाभाग वदनो वदताम् वर कथाम् भागवतीम् पुण्याम् यथाह भगवाञ्छुकः कस्मिन् युगे प्रवृत्तेयम् स्थाने वाकेन हेतुना कुतः सञ्चोदितः कृष्णः कृतवान् संहिता मुनिः तस्य पुत्रो महायोगे समदृङ्निर्विकल्पकः एकान्तमतिरुन्निद्रो गूढो मूढ इवेयते दृष्ट्वा नुयान्तिम् ऋषिमात्मजमप्यनग्नम् देव्यो ह्रिया परिदधुर्न सुतस्य चित्रम् तद्वीक्ष्य पृच्छति मुनो जगदुस्तवास्ति स्त्रीपुंविदा न तु सुतस्य विविक्तदृष्टेः कथमालक्षित पौरे सम्प्राप्तः कुरु जङ्गलान् उन्मत्तमूकजडवत् विचरन् गजसाह्वये कथम् वा पाण्डवे यस्य राजर्षेर्मुनिना सह संवाद समभूत्तात् यत्रैषा सात्वते श्रुतिः स गोदोहन मात्रम् हि गृहेषु गृहमेधिनाम् अवेक्षते महाभागस्तीर्थे कुर्वस्तदाश्रमम् अभिमन्युसुतम् सूत प्राहुर्भागवतोत्तमम् तस्य जन्म महाश्चर्यम् कर्माणि च गृणीहिनः स सम्राट् कस्य वा हेतोः पाण्डूनाम् मानवर्धनः
प्रायोपविष्टो गङ्गायाम् अनादृत्याधिराट् श्रियम् नमन्ति यत्पादनिकेतमात्मनः शिवाय हानीय धनानि शत्रवः कथं सवेराश्रियमङ्गदुस्त्यजाम् युवेशतोस्त्रष्टुमहो सहासुभिः शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्ति नात्मार्थमसौ पराश्रयम् मुमोच निर्विद्य कुतः कलेबरम् तत्सर्वम् न समाचक्ष्व पृष्टो यदिह किञ्चन मन्ये त्वाम् विषये वाचाम् स्नातमन्यत्र छान्दसात् सूत उवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशराद्योगे वासव्याम् कलया हरेः स कदाचित् सरस्वत्या उपस्पृष्ट्य जलम् शुचे विवेक्तदेश आसेना उदते रविमण्डले परावरज्ञ स ऋषिः कालेनाव्यक्तरंहसा युगधर्मव्यतिकरम् प्राप्तम् भुवि युगे युगे भौतिकानाम् च भावानाम् शक्तिह्रासम् च तत्कृतम् अश्रद्धधान्नान्यसत्त्वान् दुर्मेधान् ह्रसितायुषः दुर्भगाश्च जनान् वेक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणाम् यत् दद्यो हितममोघगृक् चातुरहोत्रम् कर्म शुद्धम् प्रजानाम् वीक्ष्य वैदिकम् व्यदधाद्यज्ञसन्तत्यै वेदमेकम् चतुर्विधम् ऋग्यजुसामथार्वाख्याम् वेदाश्चत्वार उद्धृताः इतिहासपुराणम् च पञ्चमो वेद उच्यते तत्र वेदधर पैलः सामगो जैमिनिः कविः वैशम्पायन एवैको निष्णातो यजुषामुत अथर्वाङ्गिरसामासेत् सुमन्तुर्दारणो मुनिः इतिहासपुराणानाम् पितामेरौ महर्षणः त एतर्षयो वेदम् स्वम् स्वम् व्यस्यन्ननेकधा शिष्ये प्रशिष्येस्तच्छिष्ये वेदास्ते शाखिनो भवन् त एव वेदा दुर्मेधे धार्यन्ते पुरुषैर्यथा एवम् चत्वार भगवान् व्यास कृपणवत्सलः त्रिशूद्रद्विजबन्धूनाम् त्रहि न श्रुतिगोचरा कर्म श्रेयसि मूढानाम् श्रेय एवम् भवेदिह इति भारतमाख्यानम् कृपया मुनिना कृतम् एवम् प्रवृत्तस्य सदा भूतानाम् श्रेयसि द्विजाः सर्वात्मकेनापि यदा न तुस्य हृदयम् ततः नाते प्रसिद्धृतजयः सरस्वत्यास्तटे शुचौ वितर्कयन् विविक्तस्थ इदम् प्रोवाच धर्मवित् धृतव्रतेन हि मया छन्दांसि गुरवोऽग्नयः मान्यता निर्व्यलेकेन गृहीतम् चानुशासनम् भारतव्यपदेशेन याम्नायार्थश्च दर्शितः दृश्यते यत्र धर्मादि स्त्रीशूद्रादिभिरप्युत तथापि बत मे दह्यो ह्यात्मा चैवात्मना विभुः असम्पन्न इवाभाते ब्रह्मवर्चस्य सत्तमः किम वा भागवता धर्मा न प्रायेण निरूपिताः प्रियाः परमहंसानाम् त एव यच्युतप्रियाः तस्यैवमखिलमात्मानम् मन्यमानस्य खिद्यतः कृष्णस्य नारदोऽभ्यागात् आश्रमम् प्रागुदाहृतम् तमभिज्ञाय सहसा प्रत्युत्थायागतम् मुनिः पूजयामास विधिवन् नारदम् सुरपूजितम् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषीयोपाख्याने चतुर्थोऽध्यायः। अथ पंचमोऽध्यायः। भगवान के यश कीर्तन की महिमा और देवर्षि नारद जी का पूर्व चरित्र। सूत उवाच अथ तम् सुखमासेन उपासेनम् बृहच्छ्रवाः देवर्षि प्राह विप्रर्षिम् वीणापाणिस्मयन्निव। नारद उवाच पाराशर्य महाभाग भवतः कच्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा जिज्ञासितम् सुसम्पन्नम् अपि ते महद्भुतम् कृतवान् भारतम् यस्त्वम् सर्वार्थ परिबृंहितम् जिज्ञासितमधेतम् च
यत्तद् ब्रह्म सनातनम् अथापि शोचस्यात्मानम् अकृतार्थ इव प्रभो। व्यास उवाच अस्त्येव मे सर्वमिदम् त्वयोक्तम् तथापि नात्मा परितुष्यते मे तन्मूलमव्यक्तमगाधबोधम् पृच्छामहे त्वात्मभवात्मभूतम् स वै भवान् वेद समस्तगुह्यम् उपासितो यत्पुरुषः पुराणः परावरेशो मनसैव विश्वम् सृजत्यवत्यत्तिगुणैरसङ्गः त्वम् पर्यटन्नर्क इव त्रिलोके मन्तश्चरो वायुरिवात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रतैः स्नातस्य मे न्यूनमलम् विचक्ष्व। श्रीनारद उवाच भवतानुदित प्रायम् यशो भगवतो मलम् येनैवासो न तुष्येत मन्ये तद्दर्शनमखिलम् यथा धर्मादयश्चार्था मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा यन्वर्णितः न यद्वचश्चत्र पदम् हरिर्यशो जगत्पवित्रम् प्रगृणीत कर्हिचित् तद्वायसम् तीर्थमुशन्ति मानसा न यत्र हंसा निरमन्त्युशिक्षया तद्वा विसर्गो जनतागविप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि शृण्वन्ति गायन्ति गृह्णन्ति साधव नैष्कर्म्यमप्यच्युत भाववर्जितम् न शोभते ज्ञानमलम् निरञ्जनम् कुतः पुनः शश्वत बभ्रमेश्वरे न चार्पितम् कर्म यदप्यकारणम् अथो महाभाग भवान् मोघदृक् शुचे श्रवा सत्यरतो धृतव्रतः उरुक्रमस्याखिल बन्धमुक्तये समाधिनानुस्मर तद्विचेष्टितम् ततोऽन्यथा किञ्चन यद्विवक्षतः पृथग्दृशस्तत्कृतरूपनामभिः न कुत्रचित् क्वापि च दुःखिता मते लभेद्वाताहतनौरिवास्पदम् जुगुप्सितम् धर्मकृतेऽनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इतेतरस्थितो न मन्यते तस्य निवारणम् जनः विचक्षणोऽस्यार्हति वेदितुम् विभो रनन्तपारस्य निवृत्तितः सुखम् प्रवर्तमानस्य गुणैरनात्मना ततो भवान् दर्शय चेष्टितम् विभोः त्यक्त्वा स्वधर्मम् चरणाम्बुजम् हरे भजन्न पक्वोऽथ पतेत्ततो यदि यत्र क्व वा भद्रमबुद्धमुष्य किम् को वार्थ आप्तो भजताम् स्वधर्मतः तस्यैव हेतो प्रयतेत कोविदो न लभ्यते यद्भ्रमतामुपद्यथ तल्लभ्यते दुःखवदन्यत सुखम् कालेन सर्वत्र गभीररंहसा न वै जनो जातु कथञ्चनाव्रजे मुकुन्दसेव्यन्यवदङ्ग संस्कृतिम् स्मरन् मुकुन्दाङ्घ्रिपगोहनम् पुनः विहातुमिच्छेन्न रसग्रहो यतः इदम् हि विश्वम् भगवान् विवेतरो यतो जगत्स्थान निरोध सम्भवाः तद्धि स्वयम् वेद भवांस्तथापि वै प्रादेशमात्रम् भवतः प्रदर्शितम् त्वमात्मनात्मानमवेयमोगधृक् परस्य पुंसा परमात्मनः कलाम् अजम् प्रजातम् जगतः शिवायत महानुभावाभ्युदयो दिगल्यताम् इदम् हि पुंसस्तपसा श्रुतस्य वा स्विष्टस्य सूक्तस्य च बुद्धिदत्तयोः अविच्युतोऽर्थः कविभिर्निरूपितो यदुत्तमश्लोकगुणानुवर्णनम् अहम् पुरातेत भवे भवम् मुने दास्यास्तु कस्याश्चन वेदवादिनाम् निरूपितो बालक एव योगिनाम् शुश्रूषणे प्रावृषि निर्विविक्षताम् ते मय्यपेताखिल चापलिर्भके दान्ते धृतक्रीडनकेऽनुवर्तिने चक्रुः कृपाम् यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयोल्पभाषिणे उच्छिष्टलेपाननुमोदितो द्विजैः सकृस्म भुञ्जे तदपास्तकिल्बिषः एवम् प्रवृत्तस्य विशुद्धचेतसा तद्धर्म एवात्मरुचि प्रजायते तत्रान्वहम् कृष्णकथा प्रगायताम् अनुग्रहेण शृण्वम् मनोहराः ता श्रद्धया मेऽनुपदम् वृषण्वत प्रियस्रवस्यङ्गममा भवद्रुचिः।
तस्मिस्तदा लब्धरुचिर्महामुने प्रियस्रवस्य स्खलितामतिर्मम जयाहमेतत्सदसत्स्वमायया पश्येम ये ब्रह्मणि कल्पितम् परे इत्थम् शरत्प्रावृषिकावृतो हरेः विशृण्वतो मेऽनुसवम् यशोमलम् सङ्कीर्त्यमानम् बुरिभिर्महात्मभिः भक्ति प्रवृत्तात्मरजस्तमोपः तस्यैवम् मेऽनुरक्तस्य प्राश्रितस्य हतैन सह श्रद्दधानस्य बालस्य दान्तस्यानुचरस्य च ज्ञानम् गुह्यतमम् यत्तत् साक्षात् भागवतोदितम् अन्ववोचन गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहम् भगवतो वासुदेवस्य वेधसः मायानुभावमविदम् येन गच्छन्ति तत्पदम् एतत् संसोचितम् ब्रह्म तापत्रयचिकित्सतम् यदीश्वरे भगवते कर्म ब्रह्मणि भावितम् अमयो यश्च भूतानाम् जायते येन सुब्रता तदेव ह्यामयम् द्रव्यम् न पुनाति चिकित्सितम् एवम् निर्णाम् क्रिया योगा सर्वे संसृतिहेतवः त एवात्मविनाशाय कल्पन्ते कल्पिताः परे यदत्र क्रियते कर्म भगवत्परितोषणम् ज्ञानम् यत्तदधीनम् हि भक्तियोगसमन्वितम् कुर्वाणा यत्र कर्माणि भगवत्शिक्षया सकृत् गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यम् वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः सङ्कर्षणाय च इति मूर्त्यभिधानेन मन्त्रमूर्तिममूर्तिकम् यजते यज्ञपुरुषं स सम्यक् दर्शनः पुमान् इमम् स्वनिगमम् ब्रह्मन् अवेत्य-मदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यम् स्वस्मिन् भावम् च केशवः त्वमप्यदभ्रश्रुतविश्रुतम् विभोः समाप्यते येन विदाम् बुभुक्षितम् आख्याहि दुःखैर्मुहुरर्दितात्मनाम् सङ्क्लेशनिर्वाणमुशन्ति नान्यथा इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे व्यासनारद संवादे पञ्चमोऽध्यायः। अत षष्ठोऽध्यायः नारद जी के पूर्व चरित्र का शेष भाग। सूत उवाच एवम् निशम्य भगवान् देवर्षे जन्म कर्म च भूया प्रपच्छतम् ब्रह्मन् व्यास सत्यवते सुतः। व्यास उवाच भिक्षुभिर्विप्रवसिते विज्ञानादिष्टभिस्तव वर्तमानो वयस्याद्ये तथा किमकरोत् भवान् स्वायम्भुवकया वृत्त्या वर्तितम् ते परम् वयः कथम् चेदमुदस्त्राक्षे काले प्राप्ते कलेबरम् प्राक्कल्प्य विषयामेताम् स्मृतिम् ते सुरसत्तम न ह्येष व्यवधा काल एष सर्वनिराकृतिः। नारद उवाच भिक्षुभिर्विप्रवसिते विज्ञानादिष्टभिर्मम वर्तमानो वयस्याद्ये तत एतदकारशम् एकात्मजा मे जननी योषिन् मूढा च किङ्करे मय्यात्मजेनन्यगतौ चक्रे स्नेहानुबन्धनम् सस्वतन्त्रा न कल्पासेत् योगक्षेमम् ममिच्छते एषस्य हि वशे लोको योषा दारुमये यथा अहम् च तद्ब्रह्मकुले उशिवांस्तदपेक्षया दिग्देशकालाभ्युत्पन्नो बालक पञ्चहायनः एकदा निरगताम् गेहात् दोहन्तीम् निशिगाम् पथे सर्पो दशत्पदा स्पृष्टः कृपणाम् कालचोदितः तदा तदहमेषस्य भक्तानाम् शमभिप्सतः अनुग्रहम् मन्यमानः प्रातिष्ठम् दिशमुत्तराम् स्फेताञ्जनपदांस्तत्र पुरग्रामव्रजाकरान् खेटखरवटवाटिश्च वनान्युपवनानि च चित्रधातुरविचित्राद्रेन् निबभग्नभुजद्रुमान् जलाशयाच्छिवजलान् नलिने सुरसेविताः चित्रस्वने पत्ररथे बिभ्रमद्भ्रमरिस्त्रियः नलवेणुशरस्तम्भ कुशकेचकगब्बरम्
एक एवात यातोऽहम् द्राक्षम् विपिनम् महत् घोरम् प्रतिभयाकारम् व्यालोलूकशिवाजिरम् परिश्रान्तेन्द्रियात्माहम् तृटपरेतो बुभुक्षितः स्नात्वा पीत्वा हृदे नद्या उपस्पृष्टो गतश्रमः तस्मिन् निर्मनुजेरण्ये पिप्पलोपस्थ आस्थितः आत्मनात्मानमात्मस्थम् यथा श्रुतमचिन्तयम् ध्यायतश्चरणाम्भोजम् भावनिर्जितचेतसा औत्कण्ठ्याश्रुकलाक्षास्य हृद्यासिन्मेषनिर्हरिः प्रेमातिभरनिर्भिन्नम् पुलकाङ्गोतिनिर्वृतः आनन्दसम्प्लवेलेन नापश्यमुभयम् मुने रूपम् भागवतो यत्तन् मनः कान्तम् शुचापहम् अपश्यन् सहसोत्तस्थे वैक्लव्यादुर्मना इव दिदृक्षुस्तदहम् भूय प्रणिधाय मनोहृदे वीक्षमाणोऽपि नापश्यम् अवितृप्त इवातुरः एवम् यतन्त विजने मामाहागोचरो गिराम् गम्भीरश्लक्षण्या वाचा शुचा प्रशमयन्निव हन्तास्मिन् जन्मनि भावान् माम् द्रष्टुम् विहार्हते अविपक्वकषायाणाम् दुर्दशोऽहम् कुयोगिनाम् सकृद्यद्दर्शितम् रूपम् एतत् कामायते नघ मत्कामशनकै साधुः सर्वान् मुञ्चति यच्छयान् सत्सेवया दीर्घयाते जाता मयि दृढा मतिः हित्वा वध्यमिमम् लोकम् गन्ता मज्जनतामसे मतिर्मयि निबद्धेयम् न विपद्येत कर्हिचित् प्रजासर्ग निरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्तो परराम तन्महत् भूतम् नभो लिङ्गमलिङ्गमीश्वरम् अहम् च तस्मै महताम् महीयसे सृष्णावनामम् विदधेऽनुकम्पितः नामान्यनन्तस्य हतत्र पठन् गुह्यानि भद्राणि कृतानि च स्मरन् गाम्पर्यटस्तुष्टमनागतस्पृहः कालम् प्रतीक्षन् विमदो विमत्सरः एवम् कृष्णमतिर्ब्रह्मन् असक्तस्यामलात्मनः कालः प्रादुरभूत्काले तडित्सोदामनि यथा प्रयुज्यमाने मयिताम् शुद्धाम् भागवतीम् तनुम् आरब्धकर्म निर्वाणो न्यपतत्पञ्चभौतिकः कल्पान्त इदमादाय शयानिम्भस्तु दन्वता शशयिशोरनुप्राणम् विविशेन्तरहम् विभो सहस्रयुगपर्यन्ते उत्थायेदम् सृच्छतः मरीचिर्मिश्रा ऋषया प्राणेभ्योऽहम् च जज्ञिरे अन्तर्बहिश्च लोकास्त्रीन् पर्यम्यस्कन्दितव्रतः अनुग्रहान् महाविष्णो रविघातगते क्वचित् देवदत्तामिमाम् वीणाम् स्वरब्रह्म विभूषिताम् मूर्छयित्वा हरिकथाम् गायमानश्चराम्यहम् प्रगायत स्ववेद्याणे तीर्थपादप्रियस्रवाः आहूत इव मे शीघ्रम् दर्शनम् याति चेतसे एतद्ध्यातुरचित्तानाम् मात्रा स्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्चानुवर्णयन् यमादिभिर्योगपथे कामलोपहतो मुहुः मुकुन्द सेवया यद्वत् तथात्माद्धा न शाम्यते सर्वम् तदिदमाख्यातम् यत्पृष्टोऽहम् त्वया नघ जन्म कर्म रहस्यम् मे भवतश्चात्मतोषणम् सूत उवाच एवम् सम्भाष्य भगवान् नारदो वासवे सुतम् आमन्त्र वीणाम् रणयन् जयो यादृक्षिचो मुने अहो देवर्षि धन्योऽयम् यत्कीर्तिम् शार्ङ्गधन्वनः गायनमाद्यनिदम् तन्त्र्या रमयत्यातुरम् जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे व्यासनारदसंवादे षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः प्रारभ्यते। अश्वत्थामा द्वारा द्रौपदी के पुत्रों का मारा जाना और अर्जुन के द्वारा अश्वत्थामा का मान मर्दन। शौनक उवाच निर्गते नारदे सूता भगवान् बादरायणः श्रुतवांस्तदभिप्रेतम्
तथा किमकरोद् विभुः? सूत उवाच ब्रह्मनद्यां सरस्वत्याम् आश्रम पश्चिमे तटे शम्याप्रास इति प्रोक्ता ऋषीणां सत्रवर्धनः। तस्मिन् स्व आश्रमे व्यासो बदरे शर्णमण्डिते आसेनोप उपस्पृश्य प्रणिदद्यो मनः स्वयम् भक्तियोगेन मनसे सम्यक् प्राणिहिते मले अपश्यत् पुरुषम् पूर्वम् मायां च तदपाश्रयाम् यया सम्मोहितो जीव आत्मानं त्रिगुणात्मकम् परोऽपि मनुतेनर्थम् तत्कृतम् चाभिपद्यते अनर्थोपशमम् साक्षात् भक्तियोगमदोक्षजे लोकस्याजानतो विद्वांस् चक्रे सत्त्वत् संहिता यस्याम् वै श्रूयमाणायाम् कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापः स संहिता भागवतीम् कृत्वानुक्रम्य चात्मजम् शुकमध्यापयामास निवृत्तिनिरतम् मुनिः। शौनक उवाच स वै निवृत्तिनिरत सर्वत्रोपेक्षको मुनिः कस्य वा बृहति मेतात् आत्मा रामसमभ्यसत्। सूत उवाच आत्मा रामाश्च मुनयो निर्ग्रन्थ अप्यरुक्रमे कुर्वन्त्यहेतु किम् भक्तिम् इत्थम् भूतगुणो हरिः। हरिर्गुणाक्षिप्तमते भगवान् बादरायणिः अद्य गानमहदाख्यानम् नित्यम् विष्णुजनप्रियः परीक्षितोत्तराजर्षे जन्म कर्म विलापनम् संस्था च पाण्डुपुत्राणाम् वक्षे कृष्णकथोदयम् यथा मृधे कौरवसृञ्जयानाम् वीरेष्वथो वीरगतिम् गतेषु वृकोदरा विद्धगदाभिमर्श भग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तुप्रियम् द्रोणिरते स्म पश्यन् कृष्णासुतानाम् स्वपताम् शिरांसे उपाहरद् विप्रियमेव तस्य जुगुप्सितम् कर्म विगर्हयन्ते माता शिशूनाम् निधनम् सुतानाम् निशम्य घोरम् परितप्यमाना तदा रुदद्वाष्पकलाकुलाक्षे ताम् सान्त्वयन्नाह किरीटमाले तदा शुचस्ते प्रमृजामि भद्रे यद् ब्रह्मबन्धो शिर आततायिनः गाण्डीव मुक्तिर्विशिखेरुपाहरे त्वाक्रम्य यत्स्नास्यसि दग्धपुत्रा इति प्रियाम्बलगु विचित्र जल्पैः ससान्त्वयत्वाच्युतमित्रसूतः अन्वाद्रवद्दंशित उग्रधन्वा कपिध्वजो गुरुपुत्रम् रथेन तमापतन्तम् स विलक्ष्य दूरात् कुमारहोद्विग्नमना रथेन पराद्रव प्राणपरिप्सुरुर्भ्याम् यावद्गमम् रुद्रभयाद्यथार्कः यदा शरणमात्मानम् ऐक्षत शान्तवाजिनम् अस्त्रम् ब्रह्मशिरो मेने आत्मतारम् द्विजात्मजः अथोपस्पृश्य सलिलम् सन्दधे तत्समाहितः अजानन्नुपसंहारम् प्राणकृच्छ उपस्थिते ततः प्रादुष्कृतम् तेजः प्रचण्डम् सर्वतो दिशम् प्राणापदमभिप्रेक्ष्य विष्णुम् जिष्णुरुवाचः अर्जुन उवाच कृष्ण कृष्ण महाबाहो भक्तानामभयङ्कर त्वमेको दह्यमानानाम् मपवर्गोऽसि संस्कृते त्वमाद्य पुरुषः साक्षात् ईश्वर प्रकृते परः मायाम् व्युदस्य चिच्छक्त्या कैवल्ये स्थित आत्मने स एव जेव लोकस्य माया मोहित चेतसः विदत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणम् तथायम् चावतारस्ते भुवो भारजिहिर्षया स्वानाम् चानन्यभावानाम् मनुध्यानाय चासकृत् किमिदम् स्वित्कुतो वेते देवदेव न वेद्म्यहम् सर्वतो मुखमायाते तेजः परमदारुणम् श्रीभगवानुवाच वेत्थेदम् द्रोणपुत्रस्य ब्राह्ममस्त्रम् प्रदर्शितम् नैवासो वेद संहारम् प्राणबाधो उपस्थिते न यस्यान्यतमम् किञ्चित् अस्त्रम् प्रत्यवकर्षणम् जयस्रतेज उन्नद्धम् अस्त्रज्ञो ह्यस्त्रतेजसा। सूत उवाच श्रुत्वा भगवता प्रोक्तम् फाल्गुनः पर्वेरः स्पृष्ट्वा पस्तम् परिक्रम्य ब्राह्म्यम् ब्राह्माय सन्दधे
संघात्यान्योन्यमुभयो तेजसी शरसंवृते आवृत्य रोदसीखं च ववृधातिर्कवह्निवत् दृष्ट्वास्त्रतेजस्तुतयो स्त्रीलोकान् प्रदहन् महत् दह्यमाना प्रजा सर्वाः सांवर्तकमसंसत प्रजोपप्लवमालक्ष्य लोकव्यतिकरं च तम् मतं च वासुदेवस्य सञ्जहारार्जुनोद्वयम् तत आसाद्य तरसा दारुणम् गौतमे सुतम् बबन्धामर्षताम् राक्ष पशुम् रशनया यथा शिबिराय निषेदन्तम् दाम्नाम् बद्ध्वा रिपुम् बलात् प्राहार्जुनम् प्रकुपितो भगवानम् भुजेक्षणः मैनम् पार्थार्हसे त्रातुम् ब्रह्मबन्धुमिमम् जहि योऽसावनागस सुप्तान् अवधेन्निशिबालकान् मत्तम् प्रमत्तमुन्मत्तम् सुप्तम् बालम् स्त्रियम् जडम् प्रपन्नम् विरथम् भेतम् न रिपुम् हन्ति धर्मवित् स्वप्राणान् य परप्राणे प्रपुष्णात्यघृणखलः तद्वदस्तस्य हि श्रेयो यद्दोषाद्यात्यधः पुमान् प्रतिश्रुतम् च भवता पाञ्चाल्ये शृण्वतो मम आहरिष्ये शिरस्तस्य यस्ते मानिनि पुत्रः तदसौ वध्यताम् पाप आतताय्याम् त्मबन्धुः भर्तुश्च विप्रियम् वीर कृतवान् कुलपांसनः एवम् परेक्षता धर्मम् पार्थ कृष्णेन चोदितः नच्छद्दन्तु गुरुसुतम् यद्यप्यात्महनम् महान् अथोपेत्य स्वशिबिरम् गोविन्दप्रियसारथिः न्यवेदयत्तम् प्रियायै शोचन्त्या आत्मजान् हतान् ततारतम् पशुवत्पाशबद्धम् अवाङ्मुखम् कर्म जुगुप्सितेन निरीक्ष कृष्णापकृतम् गुरोस्तुतम् वामस्वभावा कृपया न नाम च उवाच च सहन्त्यस्य बन्धनानयनम् सते मुच्यताम् मेषा ब्राह्मणो नितराम् गुरुः सरहस्यो धनुर्वेद सविसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धम् पत्न्यास्ते नान्वगाद्वीरसुकृपि तद्धर्मज्ञ महाभाग भवद्भिर्गौरवम् कुलम् वृजिनम् नार्हते प्राप्तुम् पूज्यम् वन्द्यमभिक्षणशः मारोदेदस्य जननी गौतमे पतिदेवता यथाहमृतवत्सार्ता रोदिम्यश्रुतमुखी मुहुः ये कोपितम् ब्रह्मकुलम् राजन्ये रजितात्मभिः तत्कुलम् प्रदहत्यासु सानुबन्धम् सुचार्पितम् सूत उवाच धर्म्यम् न्यायम् सकरुणम् निर्व्यलेकम् समम् महत् राजा धर्मसुतो राज्ञा प्रत्यनन्दद्वचो द्विजाः नकुलः सह देवश्च युयुधानो धनञ्जयः भगवान् देवकी पुत्रो ये चान्ये याश्च योषितः तत्राहमर्षितो भीमः तस्य श्रेयान् वद स्मृतः न भर्तुर्नात्मनश्चार्थे योहन सुप्तान् शिशून् वृथा निशम्य भीम गदितम् द्रौपद्याश्च चतुर्भुजः आलोक्य वदनम् सख्यो हृदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्य आतताये वदार्हणः मयेवो भयमाम्नातम् परिपाह्यनुशासनम् कुरु प्रतिश्रुतम् सत्यम् यत्तत् सान्त्वयता प्रियम् च भीमसेनस्य पाञ्चाल्याम् मह्यमेव च सूत उवाच अर्जुन सहसाज्ञाय हरिर्हार्दमथासिना मणिम् जहार मूर्धन्यम् द्विजस्या सह मूर्धजम् विमुच्य रशनाद्बद्धम् बालहत्या हतप्रभम् तेजसा मणिना हीनम् शिबिरान्निरयापयत् वपनम् द्रविणादानम् स्थानान्निर्यापणम् तथा एष हि ब्रह्मबन्धूनाम् वधो नान्योऽस्ति दैहिकः पुत्रशोकातुरा सर्वे पाण्डवा सह कृष्णया स्वानाम् मृतानाम् यत्कृत्यम् चक्रुर्निर्हरणादिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे द्रोणिनिग्रहो नाम 7मोऽध्यायः।
अथ अष्टमोऽध्यायः। गर्भ में परीक्षित की रक्षा, कुंती के द्वारा भगवान की स्तुति और युधिष्ठिर का शोक। सूत उवाच अथ ते संपरेतानाम् स्वानामुदकमिच्छताम् दातुम् स कृष्णा गंगायाम् पुरस्कृत्य ययोस्त्रियः ते निनियोदकम् सर्वे विलप्य च भृशम् पुनः आप्लुता हरिपादाब्ज रजपूतसरिज्जले तत्रासेनम् कुरुपतिम् धार्तराष्ट्रम् सहानुजम् गान्धारीम् पुत्रशोकार्ताम् प्रथाम् कृष्णाम् च माधवः सत्वयामास मुनिभिः हतबन्धूंश्चोचार्पितान् भूतेषु कालस्य गतिम् दर्शयन्न प्रतिक्रियाम् साधयित्वा जतः शत्रो स्वम् राज्यम् कितविर्हृतम् घातयित्वा सतो राज्ञः गचस्पर्शक्षतायुषः याजयित्वा स्वमेधैस्तम् त्रिभिरुत्तमकल्पकैः तद्यशः पावनम् दिक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च सेनयोद्धव संयुतः द्वैपायनादिभिः विप्रैः पूजितैः प्रतिपूजितः गन्तुम् कृतमतिर्ब्रह्मन् द्वारकाम् रथमास्थितः उपलेभे विधावन्तीम् उत्तरम् भयविह्वलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यम् त्वदभयम् पश्ये यत्र मृत्यु परस्परम् अविद्रवति मामेश शरस्तप्तायसो विभो कामम् दहतु माम् नाथ मामे गर्भो निपात्यताम्। सूत उवाच उपधार्य वचस्तस्य भगवान् भक्तवत्सलः अपाण्डवमिदम् कर्तुम् द्रोणैरस्त्रमबुध्यत तय्येवाथ मुने श्रेष्ठ पाण्डवा पञ्चसायकान् आत्मनो विमुखान् देप्तान् लक्ष्यास्त्राण्युपपादतुः व्यसनम् वीक्ष्य तत्तेषाम् अन्यविषयात्मनाम् सुदर्शनेन स्वास्त्रेण स्वानाम् रक्षाम् व्यधाद्विदुः अन्तस्थ सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भम् वैराट्यात् कुरुतन्तवे यद्यप्यस्त्रम् ब्रह्मशिर त्वमोघम् च प्रतिक्रियम् वैष्णवम् तेज आसाद्य समशाम्यत् भृगोद्वः मामस्ताह्येतदाश्चर्यम् सर्वाश्चर्यमयेच्युते य इदम् मायया देव्या सृजत्यवति हन्त्यजः ब्रह्म तेजो विनिर्मुक्ते रात्मजे सह कृष्णया प्रयाणाभिमुखम् कृष्णम् इदमाह प्रथासते। कुन्ती उवाच नमस्ये पुरुषम् त्वाद्यम् ईश्वरम् प्रकृते परम् अलक्ष्यम् सर्वभूतानाम् अन्तर्बहिरवस्थितम् माया जवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहंसानाम् मुनीनाम् ममलात्मनाम् भक्तियोगविधानार्थम् कथम् पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यथा ऋषिकेशखलेन देवकी कंसेन रुद्धाति चिरम् शुचार्पिता विमोचिताहम् च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विषान्महाग्ने पुरुषात् ददर्शनात् असत्सभाया वनवासकृच्छतः मृधे मृधेनेकमहारथास्त्रतो द्रोण्यस्त्रतश्चाश्च हरेभिरक्षिताः विपदः सन्तु न शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनम् यस्यात् अपुनर्भव दर्शनम् जन्मेश्वर्यश्रुतश्रीभिः एधमानमदप्पुमान् नैवार्हत्य विधातुम् वै त्वमकिञ्चन गोचरम् नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः मन्ये त्वाम् कालमीशानम् अनादिनिधनम् विभुम् समम् चरन्तम् सर्वत्र भूतानाम् यन्मिथः कलिः न वेद कश्चित् भगवश्चिकीर्षितम् तवेहमानश्च नृणाम् विडम्बनम् न यस्य कश्चित् दयितोऽस्ति कर्हि चेत्
द्वेष्यश्च यस्मिन् विषमामतिर्नृणाम् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यङ् नृषसु यादस्तु तदत्यन्त विडम्बनम् गोप्या ददे त्वहि कृतागसदामतावत् याते दशाश्रुकलिलाञ्जन सम्भ्रमाक्षम् वक्त्रम् निनीय भयभावनया स्थितस्य सा माम् विमोहयति भेरपि यद्बिभेते केचिदाहुरजम् जातम् पुण्यश्लोकस्य कीर्तये यदो प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्याम् याचितोऽभ्यगात् अजस्त्वमस क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान्ये भुवो नाव इवो दधौ सेदन्त्या भूरि भारेण जातो ह्यात्मभुवार्थितः भवेस्मिन् क्लिश्यमानानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृह्णन्त्यभीष्णशः स्मरन्ति नन्दन्ति तवेहितम् जनाः त एव पश्यन्त्यचिरेण तावकम् भव प्रबाहो परमम् पदाम्बुजम् अप्यद्य नस्त्वम् सुकृते हित प्रभो जिहाससे स्वित्सुहृदोऽनुजे विनः येषाम् न चान्यद्भवता पदाम्बुजात् परायणम् राजसयोजितम् हसाम् केवयम् नाम रूपाभ्याम् यद्वेषः पाण्डवाः भवतो दर्शनम् यर्हि ऋषिकाणाम् निवेशितुः नेयम् शोभ्यस्यते तत्र यदेन्दानिम् गदाधर त्वत्पदैरङ्किता भाते स्वलक्षणविलक्षितैः इमे जनपदा स्विद्धा सुपक्वोषधिविरुधः वनाद्रिन्नद्युदन्वन्तो ये दन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमम् छिन्दे दृढम् पाण्डुषु वृष्णिषु त्वयि मेऽनन्य विषया मतिर्मधुपते सकृत् रतिमुद्वहता दग्धा गङ्गे भोगमुदन्वते श्रीकृष्ण कृष्ण सक वृष्ण ऋषभावनिधृग् राजन्यवंशदहना नपवर्गवेद्य गोविन्द गोद्विज सुरार्तिहरावतार योगेश्वराखिल गुरो भगवन् नमस्ते सूत उवाच पृथयेत्थम् कलपदै परिणूताखिलोदयः मन्दम् जहास वैकुण्ठो मोहयन्निव मायया ताम् बाढमित्युपामन्त्र्य प्रविश्य गजसा वयम् स्त्रियश्च स्वपुरम् यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाद्यैरेश्वरे हाग्ये कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपीतिहासे नाबुध्यत शुचार्पितः आह राजा धर्मसुत चिन्तयन् सुहृदाम् वदम् प्रकृतेनात्मना विप्राः स्नेहमोहवशम् गतः अहो मे पश्यता ज्ञानम् हृदि रूढम् दुरात्मनः पारक्यस्यैव देहस्य बह्वयो मे क्षोणिहिर्हता बालद्विजसुरिन्मित्र पितृभ्रातृगुरुद्रुहः न मे स्यान्निरयान्मोक्षो यपि वर्षायुतायुतैः नैनो राज्ञा प्रजा भरतो धर्मयुद्धे विधोद्विषाम् इति मे न तु बोधाय कल्पते शासनम् वचः स्त्रीणाम् बद्धत बन्धूनाम् द्रोहो योऽसाभिहोत्थितः कर्मभिर्गृहमेधेये नाहम् कल्पो व्यपोहितुम् यथा पङ्केन पङ्काम्ब सुरया वा सुराकृतम् भूतहत्याम् तथैवैकाम् न यज्ञर्माष्टुमर्हते इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे कुन्तीस्तुतिर्युधिष्ठिरानुतापो नामाष्टमोऽध्यायः। अथ नवमोऽध्यायः प्रारभ्यते। युधिष्ठिर का भीष्म जी के पास जाना और भगवान श्री कृष्ण की स्तुति करते हुए भीष्म जी का प्राण त्याग करना। सूत उवाच इति भीता प्रजाद्रोहात् सर्वधर्म विवत्सया ततो विनशनम् प्रागात् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे सदस्वै स्वर्णभूषितै अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा भगवानपि विप्तर्षे रथेन सधनञ्जयः सतैर्व्यरोचत नृप कुबेर इव गुह्यकै दृष्ट्वा निपतितम् भूमौ दिव्यश्च्युतमिवाम्बरम्
प्रणेमो पाण्डवा भीष्मम् सानुगा सह चक्रिणा तत्र ब्रह्मर्षय सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुम् भरतपुङ्गवम् पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाज सशिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमद स्त्रितो गृत्समदो स्थितः कक्षीवान् गौतमोत्रिश्च कौशिकोत सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्येरुपेता आजग्मु कश्यपाङ्गिरसादयः तान् समेतान् महाभागान् उपलभ्य वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णम् च तत्प्रभावज्ञ आसेनाम् जगदीश्वरम् हृदिस्थम् पूजयामास माययोपात्तविग्रहम् पाण्डुपुत्रानुपासेनान् प्रश्रय प्रेम सङ्गतान् अव्याचष्टानुरागास्त्रे अन्धे भूतेन चक्षुषा अहो कष्टमहो न्यायम् यद्योऽयम् धर्मनन्दनाः जीवितुम् नार्हत क्लिष्टम् विप्रधर्माच्युताश्रयाः संस्थिते तीरथे पाण्डौ पृथा बालप्रजावधूः युष्मत्कृते बहुन् क्लेशान् प्राप्ता तोकवते मुहुः सर्वम् कालकृतम् मन्ये भवताम् च यदप्रियम् सपालो यद्वशे लोको वायोरिव घनाबलिः यत्र धर्मसुतो राजा गदापाणिवृकोदरः कृष्णोऽस्त्रे गाण्डिवम् चापम् सुहृत्कृष्णस्ततो विपत् न हस्य कर्हि चिद्राजन् पुमान् वेदविधिस्थितम् यद्विज्ञासया युक्ता मुह्यन्ति कवयोऽपि हि तस्मादिदम् दैवतन्त्रम् व्यवस्य भरतर्षभ तस्यानुविहितो नाथ पाहि प्रजाप्रभो एष वै भगवान् साक्षात् आद्यो नारायणः पुमान् मोहैन्मायया लोकम् गूढश्चरति वृष्णिषु अस्यानुभावम् भगवान् वेदगुह्यतमम् शिवः देवर्षि नारद साक्षात् भगवान् कपिलो नृप यम् मन्यसे मातुलेयम् प्रियम् मित्रम् सुहृत्तमम् अकरो सचिवम् दूतम् सौहृदाथत सारथिम् सर्वात्मना समदृशो यद्वयस्यानहङ्कृते तत्कृतम् मतिवैषम्यम् निरवध्यस्य न क्वचित् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितम् यन्मे संस्तुत्यज साक्षात् कृष्णो दर्शनमागतः भक्त्या वेश्य मनो यस्मिन् वाचा यन्नाम कीर्तनम् त्यजन् कलेवरम् योगे मुच्यते कामकर्मभिः सदैव देवो भगवान् प्रतीक्षताम् कलेवरम् यावदिदम् हि नोम्यहम् प्रसन्नः सारुणलोचनोल्लस नखाम्बुजो ध्यानपथश्चतुर्भुज सूत उवाच युधिष्ठिरस्तदा कर्ण्य शयानम् शरपञ्जरे अपृच्छद्विविधान् धर्मान् नृणेषाम् चानुशृण्वताम् पुरुषस्वभावविहितान् यथा वर्णम् यथाश्रमम् वैराग्यरागोपादिभ्याम् अम्नाम्नो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् वृथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित् धर्मम् प्रवदतस्तस्य सकाल प्रत्युपस्थितः यो योगिनश्छन्दमृत्यौ वाञ्छितस्तुत्तरायणः तदोपसंहृत्य गिरः सहस्रणे विमुक्तसङ्गम् मन आदिपूरुषे कृष्णे लसत्पेतपटे चतुर्भुजे पुरस्थिते मेलिदृग्व्यधारयत् विशुद्धया धारणया हता शुभ तदीक्षये वासु गता युधव्यध निवृत्त सर्वेन्द्रियवृत्ति विभ्रमम् स्तुष्टावजन्यम् विसृजन् जनार्दनम् श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वत पुङ्गवे विभूम्ने स्वसुखमुपगते क्वचिद्वर्ह हर्तुम् प्रकृतिमुपेयुषि यद्भव प्रवाहः त्रिभुवनकमनम् तमालवर्णम् कविकरकौरवराम्बरम् दधाने वपुरकलकुलावृताननाब्जम् विजयसखे रतिरस्तु मे नवद्या युधितुरगरजो विद्धुम्र विश्वक
कचलुलितश्रमवाद्यलङ्कृतास्ये मम निशितशतैर्विद्युद्यमान क्वच विलसत्कवचेस्तु कृष्ण आत्मा सपदि सखि वचो निशम्य मध्ये निजपरयोर्बलयोरथम् निवेश्य स्थितवति परसैनिकायुरक्षणा हृतवति पार्थ सखेरतिर्ममास्तु व्यवहितपृतना मुखाम् निरीक्ष्य स्वजनवदाद्विमुखस्य दोषबुद्ध्या कुमति महरदात्मविद्ययाय चरणरति परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञा मृतमधिकर्तुमर्प्लुवो रथस्थ धृतचरणरो अभ्यच्चलाद्गुः हरिरिवहन्तुमिबम् गतोत्तरीय शितविशिखहतो विशीर्णदंशः क्षतजपरिप्लुता आततायिनो मे प्रसवमविसरार मद्वदार्थम् स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आततोत्रे धृतहयरश्मिनि तच्छृणि क्षणीये भगवति रतिरस्तु मे मुमूर्षो यमिह निरीक्ष हता गता स्वरूपम् ललित गति विलास बलगुहास प्रणय निरीक्षण कल्पितोरुमानाः कृतमनोकृतवत्य उन्मदान्धा प्रकृतिमगनम् किल यस्य गोपवध्व मुनिगण नृपवर्ज्य सङ्कुलिन्त सदसि युधिष्ठिर राजसूय एषाम् अर्हणमुपपेद एक्षणीयो मम दृशि गोचर एष आविरात्मा तमिमहजम् शरीरभाजाम् हृदि हृदि दिष्टितमात्मकल्पितानाम् प्रतिदृशमिव नैकधार्कमेकम् समधिगतोऽस्मि विधूतभेदमोहः सूत उवाच कृष्णम् एवम् भगवते मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्ताश्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मम् ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीम् वयांसीवदिनात्यये तत्र दुन्दुभयो निर्दुर्देवमानववादिताः सशंसु साधवो राज्ञाम् खात्पेतु पुष्पवृष्टयः तस्य निर्हरणादेने सम्परे तस्य भार्गव युधिष्ठिराकारयित्वा मुहूर्तम् दुःखितो भवत् तुष्टुमुर्मुनयो हृष्टा कृष्णम् तद्गुह्यनामभिः ततस्ते कृष्णहृदया स्वाश्रमान् प्रययोः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयम् पितरम् स्वान्त्वयामास गान्धारीम् च तपस्विनीम् पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यम् धर्मेण पितृपेतामहम् विभुः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोऽध्यायः। अथ दशमोऽध्यायः। श्रीकृष्ण का द्वारकागमन। शौनक उवाच हत्वा स्वरिक्तस्पृद आततायिनो युधिष्ठिरो धर्मभृताम् वरिष्ठः सहानुजे प्रत्यवरुद्ध भोजनः कथम् प्रवृत्त किमकारशित्ततः। सूत उवाच वंशम् कुरुर्वंशदवाग्निहत्तम् सङ्ग्रोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरम् प्रीतमना बभूवः। निशम्य भीष्मोक्तमथाच्युतोक्तम् प्रवृत्तविज्ञानविदूतविभ्रमः सशासगामिन्द्र इवाजिताश्रय परिद्युपान्तामनुजानुवर्तितः कामम् बवर्ष परजन्य सर्वकामदुगामहि सचशोस्मा प्रजान् गाव पयसोदस्वितर्मुदा नद्य समुद्रा गिरय सवनस्पतिवेरुदः फलन्त्योषधय सर्वा कामवृत्तन्तु तस्य वै नाधयो व्याधय क्लेशा दैवभूतात्महेतवः अजातशत्रवा भवन् जन्तूनाम् राज्ञकर्हिचित् उषित्वा हास्तिनपुरे मासान् कतिपयान् हरिः सुहृदाम् च विशोकाय स्वसुश्च प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञात परिष्वज्याभिवाद्यतम् आरुरोह कथम् कैश्चित् परिष्वक्तोऽभिवादितः सुभद्रा द्रौपदी कुन्ते विराटतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ वृकोदरश्च धौम्यश्च स्त्रियो मत्स्यसुतादयः न सेहिरे विमुह्यन्तो विरहम् शाङ्गधन्वनः सत्सङ्गान्मुक्तदुःसङ्गो हातुम् नोत्सहते बुधः कीर्त्यमानम् यशो यस्य सकृधा कर्ण्यरोचनम्
तस्मिन् यस्तदया पार्थ सहेरन् विरहं कथम् दर्शन स्पर्शन संलाप शयानासन भोजनैः सर्वे ते निमिषैरक्षे तमनुद्रुत चेतसः वीक्षन्त स्नेह सम्बन्धा विचेलुस्तत्र तत्रः न्यरुन्नन्दुद्गलद्बाष्प मोत्कण्ठ्या देवके सुते निर्यात्यागारान्नो भद्रम् इति स्याद्वान्दवस्त्रियः मृदङ्गशङ्खभैर्यश्च वीणाप्रणवगो मुखाः धुन्दुरयानकघण्टाद्या नेदुर्दुन्दुभयस्तथा प्रसादशिखरारूढा कुरुनार्योदिदृक्षया वव्यसो कुसुमे कृष्णम् प्रेम व्रीडास्मिते क्षणाः सितात् पत्रम् जग्राह मुक्ता दाम विभूषितम् रत्नदण्डम् गुडाकेश प्रिय प्रियतमस्यः उद्धव सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाण कुसुमै रेजे मधुपते पथे अश्रूयन्ताशिष सत्या तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यमासे सञ्जल्प उत्तमश्लोकचेतसाम् कौरवेन्द्रपुरस्त्रीणाम् सर्वश्रुतिमनोहरः स वै किलायम् पुरुषः पुरातनो य एक आसेद्विशेष आत्मनि अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्यसुप्तशक्तिषु स एव भूयो निजवेद्य चोदिताम् स्वजीव मायाम् प्रकृतिम् सृक्षितिम् अनामरूपात्मनिरूपनामने विदत्समानो नुससार शास्त्रकृत् स वा अयम् यत्पदमत्र सूरयो जितेन्द्रिया निर्जितमातरिश्वनः पश्यन्ति भक्त्युक्कलितात्मनात्मना नन्वेष सत्त्वम् परिमाष्टुमर्हते स वा अयम् सख्यनुगेत सत्कथो वेदेषु गुह्येषु च गुह्यवादिवे य एक ईशो जगदात्मलीलया सृजत्यवत्यति न तत्र सज्जते यदा यधर्मेण तमोधयो नृपा जीवन्ति तत्रैष हि सत्त्वतः किल धत्ते भगम् सत्यमृतम् दयाम् यशो भवाय रूपाणि ददद्युगे युगे अहो अलम् श्लाघ्यतमम् यदोकुल महो अलम् पुण्यतमम् मधुर्वनम् यदेश पुंसाम् वृषभश्रियपते स्वजन्मना चक्रक्रमेण चाञ्चते अहो बत स्वर्यशस्त्रकरे कुशस्थले पुण्ययशस्करे भुव पश्यन्ति नित्यम् यदनुग्रहे स्थितम् स्मितावलोकम् स्वपितिम् स्मयत्प्रज्ञा नूनम् वृतस्नानहुता दिनेश्वर समर्चितो यस्य गृहेत पाणिभे पिबन्ति या सख्यधरामृतम् मुहुः व्रजस्त्रिया सम्मुहुर्दाशया या वीर्यशुल्केन हृता स्वयंवरे प्रमथ्य चेद्य प्रमुखान् हि शुष्मिणः प्रद्युम्न साम्बाम्बसुतादयो परा याश्च हृता भौमवधे सहस्रशः एता परम् स्त्रीत्वमपास्तपेशलम् निरस्तशौचम् बत साधु कुर्वते यासाम् गृहात् पुष्करलोचनपते न जात्वपेत्या हृतिभिर्हृदि स्पृशन् एवम् विदा गदन्तेनाम् सगिरपुरयोषिताम् निरीक्षणेनाभिनन्दन् सस्मित्तेन ययौ हरिः अजातशत्रुप्रतनाम् गोपेथाय मदुप्दुषः परेभ्यः शङ्कित स्नेहात् प्रायुङ्क्त चतुरङ्गिणीम् अथ दूरागतान् शौरे कौरवान् विरहातुरान् सन्निवर्त्य दृढम् स्निग्धान् प्रायास्वनगरीम् प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् सुयामुनान् ब्रह्मावर्तम् कुरुक्षेत्रम् मत्स्यान् सारस्वतान्नथ मरुद्धन्वमतिक्रम्य सौवीराभिरयोपरान् आनर्तान् भार्गवोपागात् शान्ताबाहो मनाग्विभुः तत्र तत्र हतत्रत्यै हरे प्रत्युद्यतार्हणः सायम् भेजेद् सम्प्रश्चात् गविष्टो गाम् गतस्तदा इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकागमनम् नाम 10 अध्यायः। अथ 11 अध्यायः। द्वारका में श्री कृष्ण का राजोचित स्वागत। सूत उवाच आनर्तान् सा उपव्रज्य स्ववृद्ध्याञ्जनपदान् स्वकान् दद्मो दरबरम् तेषाम् विषादम् शमयन्निव
स उच्चकाशे धवलोदरोदरो प्युरुक्रमस्याद्धरशोणशोणिमा दाद्मायमान करकञ्जसम्पुटे यथाब्जखण्डे कलहंस उत्स्वनः तमुपसृत्य निनदम् जगद्भयभयावहम् प्रत्युद्ययो प्रजा सर्वा भर्त्रे दर्शनलालसाः तत्रोपनेतबलयो रविर्दीपमिवादृताः आत्मा रामम् पूर्णकामम् निजलाभेन नित्यदा प्रत्युदफुल्लमुखा प्रोचुर् हर्षगद्गदया गिरा पितरम् सर्वसुहृदम् अवितारमिवार्भकाः न तास्मते नाथ सदाङ्घ्रिपङ्कजम् विरिञ्च वैरिञ्च सुरेन्द्रवन्दितम् परायणम् क्षेममिहेच्छताम् परम् न यत्र कालः प्रभवेत् परः प्रभो भवाय नस्त्वम् भव विश्वभावना त्वमेव माता तसुहृत्पते पिता त्वम् सद्गुरुर्न परमम् च दैवतम् यस्यानुवृत्त्या कृतिनो बभूविमा अहो सनाथा भवता स्म यद्वयम् त्रैविष्टपानामपि दूरदर्शनम् प्रेमस्मितस्निग्धनिरीक्षणाननम् पश्येम रूपम् तव सर्वसौभगम् यरहम्बुजाक्षापससार भो भवान् कुरुन्मधुनुभात सुहृद्दृक्षया तत्राब्दकोटे प्रतिमक्षणो भवेत् रविम् विनाक्ष्णो रिवर्णस्तु वाचा इति चोदरिता वाचा प्रजानाम् भक्तवत्सलः शृण्वानोऽनुग्रहम् दृष्ट्या वितन्वन् प्राविशत्पुरीम् मदभोज दशार्हार्ह कुकुरान्धकृष्णिभिः आत्मतुल्यबलैर्गुप्ताम् नागैर्भोगवतीमिव सर्वतो सर्वविभव पुण्यवृक्षलताश्रमे उद्यानोपवनारामे वृत्तपद्माकरस्त्रियम् गोपुरद्वारमार्गेषु कृतकौतुकतोरणम् चित्रध्वजपताकाग्रे रन्ता प्रतिहता तताम् सम्मार्जितमहामार्ग रथ्यापणकचत्वराम् सिक्ताम् गन्धजलेरोक्ताम् फलपुष्पाक्षताङ्कुरैः द्वारे द्वारे गृहाणाम् च दध्यक्षतफलेक्षुभिः अलङ्कृताम् पूर्णकुम्भे बलिभिर्धूपदीपकैः निशम्या प्रेष्ठमायान्तम् वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बो जाम्बवते सुतः प्रहर्षवेगोच्छसित शयनासनभोजनाः वारणेन्द्रम् पुरस्कृत्य ब्रह्मणे ससुमुलुङ्गले शङ्खतुर्यनिनादेन ब्रह्मघोषेण चादृता प्रत्युज्जग्मुरथैर्हृष्टाः प्रणयागतसाध्वसाः वारमुख्याश्च शतशो यानिस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भात कपोलबदनस्त्रियः नटनर्तकगन्धर्वाः सूतमागद्धवन्दिनः गायन्ति चोत्तमश्लोक चरितान्यद्भुतानि च भगवांस्तत्र बन्धूनाम् पौराणामनुवर्तिनाम् यथा विद्युपसङ्गम्य सर्वेषाम् मानमादधे प्रव्वाभिवादनाश्लेष करस्पर्शस्मिते क्षणैः आश्वास्य चाश्वपाकेभ्यो वरश्चाभिमतिर्विभुः स्वयम् च गुरुभिर्विप्रे सदारिस्थभिरैरपि आशीभिर्युज्यमानोऽन्ये वन्दिभिश्च विशत्पुरम् राजमार्गम् गते कृष्णे द्वारकायाकुलस्त्रियः हर्म्यान्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः नित्यम् निरीक्षमाणानाम् यदपि द्वारकौकसाम् नैव तृप्यन्ते हीदृश श्रियो धामाङ्गमच्युतम् श्रियो निवासो यस्यौरा पानपात्रम् मुखम् दृशाम् बाहवो लोकपालानाम् सारङ्गाणाम् पदाम्बुजम् सितात्पत्रव्यजनैरुपस्कृत प्रसूनवर्षे रविवर्षित पथे पिशङ्गवासावनमालया बभौ घनो यथार्कोड्डुपचापवैद्युतेः प्रविष्टस्तुम् गृहम् पित्रौ परिष्वक्ता स्वमातृभिः ववन्दे शिरसा सप्त देवके प्रमुखा मुदा तापुत्रमाङ्कमारोप्य स्नेहस्नुतपयोधराः हर्षविह्वलितात्मान शशिचुन्निर्त्रजर्जले अथा विशत स्वभवनम् सर्वकामानमनुत्तमम् प्रसादायत्र पत्नीनाम् सहस्राणि च षोडशः पत्न्या पतिम् प्रोष्य गृहानुपागतम्
विलोक्य सञ्जात मनोह महोत्सवा उत्तस्थुरारात् सहसासनाशनात् साकं व्रतिर्वेडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावा परिरेभिरे पतिम् निरुद्धमप्यास्रवदम्बुनेत्रयो विलज्जतेनां भृगुवर्यक्वेक्लवात् यद्यप्यसौ पार्श्वगतो रहो गत तथापि तस्याङ्घ्रियुगं नवं नवम् पदे पदे काविरमेत्तत्पदा चलापि यत्सेन्न जहाति कर्हिचित् एवं नृपाणां क्षितिभारजन्मना मक्षौहणेभे परिवृत्ततेजसाम् विधाय वैरं स्वसनौ यथानलम् मिथो वधेनो परतो निरायुध स एष नरलोकेऽस्मिन् नवतीर्णा स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दाम भावपिशुनाम वल्वल् गुहास्थ व्रीडावलोकनिहतो मदनोऽपि यासाम् सम्मुह्य चापमजहात् प्रमदोत्तमास्ता यस्तेन्द्रियम् विमथितुम् कुहकैर्न शेकुः तमयम् मन्यते लोको यसङ्गमपि सङ्गिनम् आत्मोपन्येन मनुजम् व्यापृणवानम् यतो बुधः एतदेशनमेषस्य प्रकृतिस्थोऽपि तद्गुणै न युज्यते सदात्मास्थे यथा बुद्धिस्तदाश्रया तम् मे निरेबला मूढा स्त्रैणम् चानुव्रतम् रहः अप्रमाणविदो भर्तो ईश्वरम् मतयो यथा इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषीयोपाख्याने कृष्णद्वारका प्रवेशो नाम 11 अध्यायः। अथ 12 परीक्षित का जन्म। शौनक उवाच अश्वत्थाम्नोपसृष्टेन ब्रह्मशिष्णोरुतेजसा उत्तराया हतो गर्भ एषेनाजीवितः पुनः तस्य जन्म महाबुद्धे कर्माणि च महात्मनः निधनं च यथैवासेत् सप्रेत्या गतवान् तथा यदिदं श्रोतुमिच्छामो गदितुं यदि मन्यसे ब्रूहि न श्रद्दधानानां यस्य ज्ञानमदाच्छुकः। सूत उवाच अपेपलद्धर्मराज पितृवधरञ्जयन् प्रजाः निःस्पृह सर्वकामेभ्यः कृष्णपादाब्जसेवया सम्पदा प्रथमो लोका महिषी भ्रातरो मही जम्बुद्वीपाधिपत्यम् यः यशश्च त्रिविधम् गतम् किं ते कामासुरस्पार्ह मुकुन्द मनसो द्विजाः अजजन्नुर्मुदम् राज्ञ क्षुदितस्य यथेत्तरे मातुर्गर्भगतो वीर सतदा भृगुनन्दन ददर्श पुरुषम् किञ्चित् दह्यमानोऽस्त्रतेजसा अङ्गुष्ठमात्रममलम् स्फुरत्पुरटमौलिनम् अपोच्य दर्शनम् श्यामम् तडिद्वाससमच्युतम् श्रीमद्दीर्घचतुर्बाहम् तप्तकाञ्चनकुण्डलम् क्षतज्जाक्षम् तदा पाणिम् आत्मना सर्वतो दिशम् परिभ्रमन्तमुलकाभम् भ्रामयन्तम् गदाम् मुहुः अस्त्रतेजस्व गदया निहारमिव गोपतिः विदमन्तम् सन्निकर्षे पर्यक्षतक इत्यसौ विधूय तदमेयात्मा भगवान् धर्मगुब्विभुः मिषतो दशमास्यस्य तत्रैवान्तर्ददे हरिः ततः सर्वगुणोदर्के सानुकूलग्रहोदये जज्ञे वंशधर पाण्डो भूया पाण्डुरिवोजसा तस्य प्रेतमना राजा विप्रेर्धौर्मकृपादिभिः जातकम् कारयामास वाच हित्वा च मङ्गलम् हिरण्यम् गामहिम् ग्रामान् हस्त्यश्वान् नृपतिर्वरान् प्रादास्त्वन्नम् च विप्रेभ्यः प्रजातीर्थे सतीर्थवित् तमोचुर्ब्राह्मणास्तुष्टा राजानम् प्रसयान्वितम् एष ह्यस्मिन् प्रजातन्तौ पुरूणाम् पौरवर्षभ दैवेन प्रतिघातेन शुक्ले संस्थामुपेयुषे रातो वोऽनुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान्नाम्ना विष्णुरात इति लोके बृहत्सवाः भविष्यति न सन्देहो महाभागवतो महान्। युधिष्ठिर उवाच अप्येष वञ्चान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तिता स्विद्यसा साधुवादेन सत्तमाः ब्राह्मणा ओचुः पार्थ प्रजापिता साक्षात् इक्ष्वाकुरिव मानवः
ब्रह्मण्य सत्यसन्धश्च रामो दाशरथिस्तथा एष दाता शरण्यश्च यथा ह्यौषे नरशिभिः यशो वितनिता स्वानाम् दोष्यन्तिरिव यज्वनाम् धन्विनामग्रणीरेष तुल्यश्चार्जुनयोद्वयो हुताश इव दुर्धर्ष समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेभ्यो हिमवान्निव ततिक्षुर्वसुदेवासो सहिष्णु पितराभिव पितामह समः साम्ये प्रसादे गिरिशोपमः आश्रय सर्वभूतानाम् यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णमनुव्रतः रन्तिदेव इवोदारो ययातिरिव धार्मिकः धृत्या बलसमः कृष्णे प्रह्लाद इव सद्ग्रहः आहतिर्षोश्वमेधानाम् वृद्धानाम् पर्युपासकः राजर्षीणाम् जनहिता शास्ता चोत्पदगामिनाम् निग्रहेता कलेरेष भुवो धर्मस्य कारणात् तक्षकादात्मनो मृत्युम् द्विजपुत्रोपसर्जितात् प्रपश्यत् उपसृत्य मुक्तसङ्गपदम् हरेः जिज्ञासितात्मया यामो मुनिर्व्याससुतादसो हित्वेदम् नृपगङ्गायाम् यास्यत्याकुतो भयम् इति राज्ञ उपादिश्य विप्रा जातककोविदाः लब्धा पचितयः सर्वे प्रतिजग्मो स्वकान् गृहान् स एष लोके विख्यातः परीक्षिदिति यत्प्रभुः गर्भे दृष्टमनुध्यायन् परीक्षेत् नरेष्विह स राजपुत्रो बवृधे आशु शुक्ल इवोड्डुपः आपूर्यमाणः पितृभिः काष्ठाभिर्वसोन्वहम् यक्षमाणो स्वमेधेन ज्ञातिद्रोहजिहासया राजा लब्धधनौ दद्यात् वन्यत्र करदण्डयोः तदभिप्रेतमालक्ष्य भ्रातरुच्युतचोदिताः धनम् प्रहेणमाजन्नो रुदिच्छान्दसि भूरिशः तेन संवृतसंभारो धर्मपुत्रो युधिष्ठिरः वाजिमेधस्त्रिभिर्भीतो यज्ञे समयजद्धरिम् आहूतो भगवान् राज्ञा याजयित्वा द्विजैर्नृपम् उवास कतिचन मासान् सुहृदाम् प्रियकाम्यया ततो राज्ञाभ्यनुज्ञात कृष्णाया सह बन्धुभिः ययो द्वारवतीम् ब्रह्मन् सार्जुनो यदुभिर्भृतः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषीयोपाख्याने परीक्षितजन्माद्युत्कर्षो नाम 12 अध्यायः। अथ 13 विदुर जी के उपदेश से धृतराष्ट्र और गांधारी का वन में जाना। सूत उवाच विदुरस्तीर्थयात्रायाम् मैत्रेय्यादात्मनो गतिम् ज्ञात्वा गाद्धास्तिनापुरम् तया वाप्तविवित्सितः यावत् कृतवान् प्रश्नान् शताकोसारवाग्रतः जातैकभक्ति गोविन्दे तेभ्यश्चोपररामः तम् बन्धुमागतम् दृष्ट्वा धर्मपुत्र सहानुजः धृतराष्ट्रो युयुत्सुश्च सूता शारद्वत पृथा गान्धारे द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपे अन्याश्च जामया पाण्डो ज्ञातया ससुतास्त्रियः प्रत्युजग्मो प्रहर्षेण प्राणम् तन्व इवागतम् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादने मम चो प्रेम बाष्पौघम् विरहोत्कण्ठ्यत्कातराः राजा तमहर्हयाञ्चक्रे कृतासन परिग्रहम् तम् भुक्तवन्तम् विश्रान्तम् आसीनम् सुखमासने प्रस्रयावनतो राजा प्राह तेषाम् च शृण्वताम् युधिष्ठिर उवाच अपि स्मरतनो युष्मत् पक्षच्छाया समेधितान् विपद्गणाद्विषज्ञाज्ञा मोचिता यत्समात्रिकाः कया वृत्त्या वर्तितम् वश्चरद्विच्छितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि सेवितानि ह भूतले भवद्विदा भागवतास्तीर्थ भूता स्वयम् विभो तीर्थे कुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता अपि न सुहृदस्ततात बान्धव कृष्णदेवताः दृष्टा श्रुता वा यदव स्वपुर्याम् सुखमासते इत्युक्तो धर्मराजेन सर्वम् तत् समवर्णयत् यथानुभूतम् क्रमशो
विना यदकुलक्षयम् नन्व प्रियम् दुर्विषहम् नृणाम् स्वयमुपस्थितम् नावेदयत् सकरुणो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमथावासेत् सत्कृतो देववत्सुखम् भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषाम् प्रीतिमावहन् अबिबद्धर्यमादण्डम् यथा बदगकारिषु यावददार शूद्रत्वम् शापाद्वर्षशतम् यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रम् कुलन्धरम् भ्रातृभिर्लोकपालाभे मुमुदै परया स्त्रिया एवम् गिर्हेषु सक्तानाम् प्रमत्तानाम् तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यताम् शीघ्रम् पश्येदम् भयमागतम् प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् काल सर्वेषाम् न समागतः येन चैवाभिपन्नोऽयम् प्राणे प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतम् वयः आत्मा च जरयाग्रस्त परगेहमुपाससे अहो महीयसे जन्तो जीवितासायया भवान् भेमापवर्जितम् पिण्डम् अदत्ते गृहपालवत् अग्निर्सृष्टो दत्तश्च गरोदाराश्च दूषिताः हृतम् क्षेत्रम् धनम् येषाम् तद्दत्तैरसुभिः कियत् तस्यापि तव दोहोऽयम् कृपणस्य जजेबिषो परत्यनिच्छतो जीर्णो जरया वाससि इव गतस्वार्थमिमम् देहम् विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् सवेधेर उदाहृतः यस्वकायात् परतो वेह जात निर्वेद आत्मवान् हृदि कृत्वा हरिम् गृहात् प्रवजेत् स नरोत्तमः अथो देचिम् दिशम् यातो स्वैरज्ञातगतिर्भवान् इतुर्वाक्प्रायश काल पुंसाम् गुणविकर्षणः एवम् राजा विदुरेणानुजेन प्रज्ञा चक्षुर्बोधित आजमेढ छित्त्वा स्वेषु स्नेहपाशान्द्रढिम्नो निश्चक्राम भ्रातृसन्दर्शताध्वा पतिम् प्रयान्तम् सुबलस्य पुत्रे पते प्रता चानुजगाम साध्वे हिमालयम् न्यस्तदण्डप्रहर्षम् मनस्विनामिव सत्सम्प्रहार अजातशत्रो कृतमेत्रो हुताग्ने विप्रान्नत्वा तिलगो भूमिरुक्मैः गृहम् प्रविष्टो गुरुवन्दनाय न चापशत् पितरौ सौबलिम् च तत्र सञ्जयमासेनम् पपच्छोद्विग्नमानसः गावल्गणेन क्वनास्तास्तो वृद्धो हेनश्च नेत्रयो अम्बा च हतपुत्रार्ता पितृभ्यः क्व गतः सुहृत् अपि मय्यकृतप्रज्ञे हतबन्धो सभार्यया आञ्च समानशमलम् गङ्गायाम् दुःखितोपपत् पितर्यो परते पाण्डौ सर्वान्न सुहृदशशून् अरक्षताम् व्यसनता पितृभ्यो कगताभितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमक्षाणो न प्रत्याहात्पीडितः विमृज्याश्रूणि पाणिभ्याम् विष्टभ्यात्मानमात्मना अजातशत्रुम् प्रत्योचे प्रभो पादावनुस्मरन् सञ्जय उवाच नाहम् वेदव्यवसितम् पितृर्वाक्कुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अथा जगाम भगवान् नारद सह तुम्बरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहम् वेद गतिम् पित्रौ भगवन् क्व गताभितः अम्बा बाहत पुत्रार्ता क्व गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अथा बभाषे भगवान् नारदो मुनिसत्तमः मा कञ्चन शुचौ राजन् यदेश्वर वशम् जगत् लोका सपाला यस्यै मे वहन्ति बलिमेषितुम् स संयत्ति भूतानि स एव वयोनक्ति च यथा गावो न से प्रोता तन्त्या बद्धा स्वदामभि वाक्तन्त्या नामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणाम् संयोगमिव गाग्यः इच्छया क्रीडतु स्याताम्
तथैवेषेच्छया नृणाम् यन्मन्यसे ध्रुवम् लोकम् अध्रुवम् वा न चोभयम् सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जय्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथम् त्वनाथा कृपणा वर्तेरस्ते च माम् विना कालकर्मगुणाधीनो देहोऽयम् पाञ्चभौतिकः कथमन्यास्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदाम् फलगोनि तत्र महताम् जीवो जीवस्य जीवनम् तदिदम् भगवान् राजन् एक आत्मात्मना स्वदृक् अन्तरोऽनन्तरो भाते पश्यतम् माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अभवायसुरद्विषाम् निष्पादितम् देवकृत्यम् अवशेषम् प्रतीक्षते तावदयूयमवेच्छग्ध्वम् भवेत् यावदेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत ऋषीणामाश्रयम् गतः स्रोतृभिः सप्तभिर्या वै स्वर्धुने सप्तधाभ्यधात् सप्तानाम् प्रेतयेनाना सप्तस्रोता प्रचक्षते स्नात्वानुसवनम् तस्मिन् भूत्वा चाग्निन्यथा विधे अभक्ष उपशान्तात्मा स आस्ते विगतैषणः जितासनो जितश्वास प्रत्याहृत षडेन्द्रियः हरिभावनया ध्वज तरजस्तत्तमो मलः विज्ञानात्मनि संयोज क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे घटाम्बरविमाम्बरे ध्वस्तमाया गुणोदर्को निरुद्ध कर्णाशयः निवर्तिताखिलाहार आस्ते स्थाणुरविचाल्चलः तस्यान्तरायो मे बाभो सन्न्यस्ताखिलकर्मणः स वा अद्यतनात् राजन् परता पञ्चमे हने कलेबरम् हास्यति स्वम् तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्यो पत्नी सहोत्तजे बहिः स्थिता पतिम् साध्वे तमग्निमनुवेक्ष्यते विदुरस्तु तदाश्चर्यम् निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्मात् गन्ता तीर्थनिषेवकः इत्युक्त्वाथ रुहत् स्वर्गम् नारद सह तुम्बरो युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाञ्छुचः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् प्रथमस्कन्धे नैमिषेयोपाख्याने 13 अध्यायः।